ओम श्री परमात्मने नमः। ओम श्री परमात्मने नमः। अब हामी प्रथम अध्यायको 36 नम्बरको श्लोकदेखि 40सम्म जानेछौँ है। हस्। निहत्य धार्तराष्ट्रान्नः निहत्य धातराष्ट्रन्नः निहत्य धार्तराष्ट्रान्नः निहत्य धातराष्ट्रन्नः निहत्य धार्तराष्ट्रान्नः निहत्य धातराष्ट्रन्नः का प्रीतिः स्यात् जनार्दन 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 निहत्य धार्तराष्ट्रान्नः निहत्य धातराष्ट्रन्नः का प्रीतिः स्यात् जनार्दन का प्रीतिः स्यात् जनार्दन निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन निहत्य धातराष्ट्रन्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् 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 हत्वैतानाततायिनः अत्वैतानततायिनः हत्वैतानाततायिनः अत्वैतानततायिनः हत्वैतानाततायिनः अत्वैतानततायिनः पापमेवाश्रयेदस्मान् पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः अत्वैतानततायिनः यिनः है पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः पापमेवाश्रयेदस्मान् हत्वैतानततायिनः इनः है ततायिनः निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन निहत्य धातराष्ट्रन्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः पापमेवाश्रयेदस्मान् ततायिनः पूर्ण श्लोक बोल्नेछौँ। निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानाततायिनः निहत्य धातराष्ट्रन्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रयेदस्मान् हत्वैतानततायिनः। सुन्दर। तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम् तस्मान्नार्हा वयं हन्तुम्
तस्मान्नार्हा वयं हन्तुं तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् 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 तस्मान्नार्हा वयं हन्तुं तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् धार्तराष्ट्रान् स्वबान्धवान् तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा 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 सुखिनः स्याम माधव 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 सुखिनः स्याम श्याम माधव सुखिनः श्याम माधव सुखिनः स्याम माधव स्वजनं हि कथं हत्वा स्वजनं हि कथं हत्वा सुखिनः श्याम माधव सुखिनः स्याम माधव स्या दीर्घ हुन्छ ल सुखिनः श्याम माधव सुखिनः स्याम माधव सुन्दर स्वजनं हि कथं हत्वा सुखिनः श्याम माधव स्वजनं हि कथं हत्वा सुखिनः स्याम माधव तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् तस्मात् नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव स्वजनं हि कथं हत्वा सुखिनः स्याम माधव पूर्ण श्लोक बोल्ने छौं तस्मान्नार्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव तस्मान्नारा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति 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 लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः लोभोपहत चेतसः यद्यप्येते न पश्यन्ति
यद्यप्येते न पश्यन्ति लोभोपहत चेतसः लोभोपहत चेतसः यद्यप्येते न पश्यन्ति लोभोपहत चेतसः यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषम् कुलक्षयं कृतं दोषं कुलक्षयकृतं दोषम् कुलक्षया कृतं दोषं कुलक्षयकृतं दोषम् कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् मित्रदोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् कुलक्षयकृतं दोषम् कुलक्षया कृतं दोषं कुलक्षयकृतं दोषम् कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् मित्रद्रोहे च पातकम् कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् यद्यप्येते न पश्यन्ति लोभोपहत चेतसः यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् कुलक्षया कृतं दोषं मित्रद्रोहे च पातकम् पूर्ण श्लोक बोल्ने छौं यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषम् मित्रद्रोहे च पातकम् यद्यप्येते न पश्यन्ति लोभोपहत चेतसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पातकः पातकम् कथं न ज्ञेयमस्माभिः कथं न जीयमस्माभिः सुन्दर कथन न यसलाई ज्ञ पनि भन्न सकिन्छ ज्ञ पनि भन्न सकिन्छ ज र य मिलेर ज्ञ बनिएको हुन चाहिँ लौकिक भाषामा यसलाई ज्ञ भनिन्छ हाम्रो वैदिक भाषामा ज्ञ भनिन्छ है ठाउँ ठाउँको अनुसार भेद पनि हुन्छ ज्ञ नै ज र य मिलेरै बनिएको नेपाली किताबहरुमा पढ्दाखेरि चाहिँ ज्ञानी भनिन्थ्यो यो चाहिँ थाहा छैन भर्खर मात्रै थाहा भएको मलाई ए ठिक छ कति पढ्दै के पढ्दाखेरि चाहिँ थाहा हुँदो रहेछ एकदम राम्रो ठिक छ ज्ञानी राम्रो हो मैले चाहिँ तपाईको भाषामा ज्ञ भन्न खोजेँ तर यो ज्ञानी हो ठिक छ कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः भिः विहि कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कथं न ज्ञेयमस्माभिः
पापादस्मान् निवर्तितुम् कथं न जीयमस्माभिः पापादस्मान् निवर्तितुम्। सुन्दर। कुलक्षयकृतं दोषम् कुलक्षये कृतं दोषं कुलक्षयकृतं दोषम् कुलक्षये कृतं दोषं कुलक्षयकृतं दोषम् क्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन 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 कुलक्षयकृतं दोषम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कथं न जीयमस्माभिः पापादस्मान् निवर्तितुम्। कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कथं न जीयमस्माभिः पापादस्मान् निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन। सुन्दर। कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्माः सनातनाः कुलधर्माः सनातनाः धर्माः सनातनाः कुलधर्माः सनातनाः कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलधर्माः सनातनः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः तनाः धर्मे नष्टे कुलं कृष्ण धर्मे नष्टे कुलं कृत्स्न कुलं कृष्ण धर्मे नष्टे कुलं कृत्स्न धर्मे नष्टे कुलं कृष्ण धर्मे नष्टे कुलं कृत्स्न धर्मे नष्टे कुलं कृष्ण मधर्मो विभवत्युत मधर्मो विभवत्युत मधर्मो विभवत्युत मधर्मो विभवत्युत मधर्मो विभवत्युत मधर्मो विभवत्युत धर्मो विभवत्युत धर्मे नष्टे कुलं कृत्स्न धर्मे नष्टे
नष्टे कुलं कृष्ण मधर्मो विभवत्युत मधर्मो मे विभवत्युत धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत पनि बोल्न सकिन्छ आदि आदि गर्दा, तर हामीले त्यसमा झन्झट नगरिकन एकसाथ बोलिदिउँ ल। धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत। धर्मे नष्टे कुलं कृष्ण मधर्मो विभवत्युत धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत। धर्मे नष्टे कुलं कृष्ण मधर्मो विभवत्युत एकसाथ बोल्दा फेरि कृत्स्न भनेर रोकिँदैन। धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत एकसाथ जोडेर बोलिन्छ, किनभने त्यहाँ संयोग छ है। कृत्स्नम शब्द हो, कृत्स्नम शब्द हो, अनि उता अधर्म हो। त्यो उता अ हुँदाखेरि यता कृत्स्नमको आदि म अमा गएर मिलेपछि पूर्ण म भयो है। हवस्। ठिकै छ। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः। कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः तनाः धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत। धर्मे नष्टे कुलं कृष्ण मधर्मो विभवत्युत विभवत्युत पूर्ण श्लोक बोलौँ ल। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत। कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः तनाः धर्मे नष्टे कुलं कृष्ण अधर्मो विभवत्युत विभवत्युत। विभवत्युत एकचोटि फेरि भनौँ। कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम अधर्मो विभवत्युत। कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः तनाः सनातनाः कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृष्ण मधर्मो विभवत्युत। ओम